हरिः ॐ नमो नमो भवते नमो नम इति नमः नमः भवति जायमानोऽन्नम् आनं गेदो केतुरुषसा उषसामेति एतग्रे अग्र इत्यग्रे भागं देवेभ्यो विददाति ददात्यायुर् आयन् नित्यायाः प्रचन्द्रमा चन्द्रमाश्चरति तिरति दीर्घं दीर्घमायुः आयुरित्यायुः शतमानं भवति शतमानमिति शतमानं भवति शतायुः शतायुः पुरुषशतायुरिति शत आयुः पुरुषशतेन्द्रिय आयुष्यतेन्द्रिय इति शतमिन्द्रिय आयुष्येव एवेन्द्रिय इन्द्रिय प्रतिष्ठति दिशतीति तिष्ठति हरिः ॐ पर्याप्त्य अनन्तराय पर्याप्त्य इति पर्याप्त्यै अनन्तराय सर्वस्तोमो अनन्तरायाय सर्वस्तोमोऽधिरात्र सर्वस्तोम इति सर्वस्तोम अधिरात्र उत्तमम् अधिरात्र इत्यधिरात्रः उत्तममः उत्तममच्युत् उत्तमम् अहर्भवति भवति सर्वस्य सर्वस्याच्यै आच्यै सर्वस्य जित्यै सर्वम् सर्वमेव एव तेन तेनाप्नोति आप्नोति सर्वं जेति सन्त्वा सिञ्चामि प्रजामायुः प्रजामिति प्रजाम् आयुर्धनम् ॐ कृष्णार्पणमस्तु हरिः ॐ ओषधयः सम्बधन्ते सोमेन सह राज्ञा यस्मै करोति ब्रह्मणस्तगम् राजान् पारयामसि ॐ अग्नेः यशस्वीः यशसेमनायोन्द्रोऽतीमभाजितीमः वयम् अयं मूर्धा परमेश्वरवक्षः समानान्नामुत्तमं श्लोको अस्तोः ॐ शतमानं भवति शतायुः पुरुषश्चतेन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठते शतं जीव शरदो वर्धमान इत्यभिनिगमो भवति शतमिति शतं दीर्घमायुतर्तः एनावर्धयन्ति शतमिनमेवाशतात्मानं भवति शतमनन्तं भवति शतमैश्वर्यं भवति शतमिति शतं दीर्घमायुः हरिः ॐ